अथैकविंशोऽध्यायः मैत्रेय उवाच मौक्तिकैः कुसुमश्रग्भिर्दुकूलैः स्वर्णतोरणैः महासुरभिर्धूपैर्मण्डितं तत्र तत्र वै चन्दनागुरुतोयार्द्र रथ्याचत्वरमार्गवत् पुष्पाक्षतफलैस्तोक्मैर्लाजैरर्चिभिरर्चितम् सवृन्दैः कदलीस्तम्भैः पूगपोतैः परिष्कृतम् तरुपल्लवमालाभिः सर्वतः समलङ्कृतम् प्रजास्तम् दीपवलिभिः संभृताशेषमङ्गलैः अभियुर्मृष्टकन्याश्च मृष्टकुण्डलमण्डिताः शङ्खदुन्धुविघोषेण ब्रह्मघोषेण चर्द्विजाम् विवेशभवनम् वीरः स्तूयमानो गतस्मयः पूजितः पूजयामास तत्र तत्र महायशाः पौराञ्जानपदांस्तांस्तान् प्रीतः प्रियवरप्रदः स एवमादीन्यनवद्य चेष्टितः कर्माणि भूयांसि महान् महत्तमः कुर्वन् शशाशावनिमण्डलम् यशः स्फीतम् निधायारुरुहे परम् पदम् सूत उवाच तदादिराजस्य यशो विजृम्भितम् गुणैरशेषैर्गुणवत्सभाजितम् क्षत्ता महाभागवतः सदस्पते कौशारविम् प्राह गृणन्तमर्चयन् विदुरौवाच सोऽभिषिक्तः पृथुर्विप्रैर्लब्धाशेषसुरार्हणः बिभ्रत्स वैष्णवम् तेजो बाह्योर्याभ्याम् दुदोहगाम् कोऽन्वस्य कीर्तिम् न शृणोत्यभिज्ञो यद्विक्रमोच्छिष्टमशेषभूपाः लोकाः सपाला उपजीवन्ति कामा मद्यापि तन्मे वदकर्म शुद्धम् मैत्रेयोवाच गङ्गायमुनयोर्नद्यो रन्तराक्षेत्रमावसन् आरब्धानेव बुभुजे भोगान् पुण्यजिहासया सर्वत्रास्खलितादेशः सप्तद्वीपैकदण्डधृक् अन्यत्र ब्राह्मणकुला धन्यत्राच्युतगोत्रतः एकदासीन्महासत्र दीक्षा तत्र दिवौकसाम् समाजो ब्रह्मर्षीणाम् च राजर्षीणाम् च सत्तमा तस्मिन्नर्हत्सु सर्वेषु स्वर्चितेषु यथार्हतः उत्थितः सदसो मध्ये ताराणामुडुराडिव प्रांशुः पीनायत भुजो गौरः कञ्जारुणेक्षणः सुनासः सुमुखः सौम्यः पीनांसः सुद्विजस्मितः व्यूढभक्षा बृहच्छ्रोणिर् बलिवल्गुद्दलोदरः आवर्तनाभिरोजस्वी काञ्चनोरुरुदग्रपात् सूक्ष्मवक्रासितस्निग्ध मूर्धजः कम्बुकन्धरः
महाधने दुकुलाग्र्ये परिधायोपवीयच व्यञ्जिताशेषगात्रश्रीर्नियमेन्यस्तभूषणः कृष्णाजिनधरश्रीमान् कुशपाणिः कृतोचितः शिशिरस्निग्धताराक्षः समैक्षतसमन्ततः ऊचिवानिदमुर्भीषः सदा संहर्षयन्निव चारुचित्रपदं श्लक्ष्णौ मृष्टं गूढमभिक्लवम् सर्वेषामुपकारार्थं तदा अनुवदन्निव राजोवाच सभ्याः शृणुत भद्रं वः साधवो य इहागतः सत्सु जिज्ञासुभिर्धर्म मा वेद्यं स्वमनीषितम् अहं दण्डधरो राजा प्रजानामिह योजितः रक्षितावृत्तिदः स्वेषु सेतुषु स्थापिता पृथक् तस्य मे तदनुष्ठानाद्यानाहुर्ब्रह्मवादिनः लोकाः स्युः कामसन्दोहा यस्य तुष्यति दिष्टदृक् य उद्धरेत्करं राजा प्रजाधर्मेष्व शिक्षयन् प्रजानां शमलं भुङ्क्ते भगं च स्वं जहाति सः तत्प्रजाभर्तृपिण्डार्थं स्वार्थमेवानसूयवः कुरुताधोक्षजधियस्तर्हि मेऽनुग्रहः कृतः यूयं तदनुमोदध्व पितृदेवर्षयो मलाः कर्तुः शास्तुरनुज्ञातुस्तुल्यं यत्प्रेत्य तत्फलम् अस्ति यज्ञपतिर्नाम केषाञ्चित् अर्हसत्तमाः इहामुत्र च लक्ष्यन्ते ज्योत्स्नावत्यः क्वचिद्भुवः मनोरुत्तानपादस्य ध्रुवस्यापि महीपतेः प्रियव्रतस्य राजर्षे रङ्गस्यास्मत्पितुः पितुः ईदृशानामथान्येष मजस्य च भवस्य च प्रह्लादस्य बलेश्चापि कृत्यमस्ति गदाभृता दौहित्रादीनृते मृत्योः शोच्यान् धर्मविमोहितान् वर्गस्वर्गापवर्गाणां प्रायेणैकात्म्यहेतुना यत्पादसेवाभिरुचिस्तपस्विना मशेषजन्मोपचितं मलं धियः सद्यः क्षिणोत्यन्वहमेधति सति यथा पदाङ्गुष्ठविनिःश्रिता सरित् विनिर्धुता शेषमनोमलः पुमा न सङ्गविज्ञानविशेषवीर्यवान् यदङ्घ्रिमूले कृतचेतनः पुनर्न संश्रितिं क्लेशवहां प्रपद्यते तमेव यूयं भजतात्मवृत्तिभिर्मनोवचः कायगुणैः स्वकर्मभिः अमायिनः कामदुघाङ्घ्रिपङ्कजं यथाधिकारा वसितार्थसिद्धयः असाभिहानेकगुणो गुणोद्धरः पृथग्विधद्रव्यगुणक्रियोक्तिभिः सम्पद्यतेऽर्थाशयलिङ्गनामभिर्
विशुद्ध विज्ञान घनः स्वरूपतः प्रधान कालाशय धर्म संग्रहे शरीर एष प्रतिपद्य चेतनाम् क्रियाफलत्वेन विभुर्विभाव्यते यथा नलो दारुषु तद्गुणात्मकः अहो ममामि वितरन्त्यनुग्रहम् हरिं गुरुं यज्ञभुजामधीश्वरम् स्वधर्मयोगेन यजन्ति मामका निरन्तरं क्षोणितले दृढव्रताः मा जातु तेजः प्रभवेन्महर्दिभिः स्थितिक्षया तपसा विद्यया च देदीप्यमाने जितदेवतानां कुले स्वयं राजकुलाद्विजानाम् ब्रह्मण्यदेवः पुरुषः पुरातनो नित्यं हरिर्यच्चरणाभिवन्दनात् अवापलक्ष्मी मनपायिनीं यशो जगत्पवित्रं च महत्तमाग्रणीः यत्सेवयाशेषगुहाशयः स्वराड् विप्रप्रियस्तुष्यति काममीश्वरः तदेव तद्धर्मपरैर्विनीतैः सर्वात्मना ब्रह्मकुलं निषेव्यताम् पुमाल्लभेतानतिवेलमात्मनः प्रसीदतोऽत्यन्तशमं स्वतः स्वयं यन्नित्यसम्बन्धनिषेवया ततः परं किमत्रास्ति मुखं हविर्भुजाम् अश्नात्यनन्तः खलु तत्त्वकोविदैः श्रद्धाहुतं यन्मुख इज्य नामभिः न वै तथा चेतनया बहिष्कृते हुताशने पारमहंस्य पर्यगुः यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धा तपो मङ्गलमौनसंयमैः समाधिना बिभ्रतिहार्थ दृष्टये यत्रेदमादर्श इवाबभासते तेषामहं पादसरोजरेणु मार्या बहेया धिकिरीटमायुः यं नित्यदा बिभ्रत आशु पापं नश्यन्त्यमुं सर्वगुणा भजन्ति गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं संवृणुते नु सम्पदः प्रसीदतां ब्रह्मकुलं गवां च जनार्दनः सानुचरश्च मह्यम् मैत्रेय उवाच इति ब्रुवाणं नृपतिं पितृदेवद्विजातयः तुष्टुर्हृष्टमनसः साधुवादेन साधवः पुत्रेण जयते लोका निति सत्यवती श्रुतिः ब्रह्मदण्डहतः पापो यद्वेनोत्यतरत्तमः हिरण्यकशिपुश्चापि भगवन्निन्दयातमः विविक्षुरत्यगात् सूनो प्रह्लादस्यानुभावतः
वीरवर्य पिता पृथ्व्या समाः संजीव शाश्वतीः यस्येदृश्यच्युते भक्तिः सर्वलोकैकभर्तरी। अहो वयम् ह्यद्य पवित्रकीर्ते त्वय्यैव नाथेन मुकुन्दनाथाः। य उत्तमश्लोकतमस्य विष्णोर्ब्रह्मण्यदेवस्य कथाम् व्यनक्ति नात्यद्भुतमिदम् नाथ तवाजीव्यानुशासनम् प्रजानुरागो महताम् प्रकृतिः करुणात्मनाम्। अद्य नस्तमसः पारस्त्वयोपासादितः प्रभो भ्राम्यताम् नष्टदृष्टीनाम् कर्मभिर्दैवसङ्गितैः। नमो विवृद्धसत्त्वाय पुरुषाय महीयसे यो ब्रह्मक्षत्रमाविश्य बिभर्तीदम् स्वतेजसा। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् चतुर्थस्कन्धे एकविंशोऽध्यायः।